दशकं 10 सृष्टिभेद वर्णनै वैकुण्ठवर्धितबलोध भवत्प्रसादाद् अम्भोजयोनि रसृजत् किल जीवदेहान् स्तास्नूनि भूरुह मयानि तथा तिरश्चां जातिर्मनुष्यनिवहानभि देवभेदान् मिथ्याग्रहास्मि मति रागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दाम तामस पदार्थ विधानदूनः तेने त्वदीय चरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रगोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो अजनिमृडो भवदेकदेशः नामानि मे कुरुपदानि चः विरिञ्चेदि आदौ रुरोद किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृति रुद्रसङ्घ सम्पूर्यमाण भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चर मङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरा क्रतुमुनि पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मादिकान् अभिसृजन्नथ कर्दमं च वाणीं विधाय विधिरङ्गज सङ्कुलोऽभूत् त्वद्बोधितैः सनकमुखैः तनूजैः उद्बोधितश्च विरराम तमो विमुञ्जन् वेदान् पुराणनिवहानभि सर्वविद्याः कुर्वन् निजाननगणाच्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय स सर्गवृद्धिम् अप्राप्नुवं तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्म नुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् गोपिकाजीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।